ओम सर्वमंगलमांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबिके गौरी नारायणी नमस्तुते। सृष्टिस्थिति विनाशानं शक्तिभूते सनातनी गुणाश्रय गुणमय्ये नारायणी नमस्तुते। ओम शरणागत दीनार्थ परित्राण परायणे सर्वस्यार्ति हरे देवी नारायणी नमस्तुते। ओम हंसयुक्त विमानस्थे ब्रह्माणि रूपधारिणी कौशाम्बक्षरिके देवी नारायणी नमस्तुते। त्रिशूल चंद्राहिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणी नमस्तुते। ओम मयूर कुक्कुटवृते महाशक्तिधरे नघे कौमारी रूपसंस्थाने नारायणी नमस्तुते। शंख चक्र गदा सारंग गृहीत परमायुधे प्रसीद वैष्णवी रूपे नारायणी नमस्तुते। ओम गृहीतोग्र महाचक्रे द्रष्टो वसुंधरे वराहरूपिणी शिवे नारायणी नमस्तुते। ओम नृसिंहरूपेण अग्रेण हन्तुं दैत्यां कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणी नमस्तुते। किरीटिनि महावज्रे सहस्रनयनज्ज्वले मृतप्राणहरे चेन्द्री नारायणी नमस्तुते। शिवदूति स्वरूपेण हतदैत्य महाबले घोररूपे महालाभे नारायणी नमस्तुते। ओम दंष्टाकरालवदने शिरोमाला विभूषणे चामुंडे मुंडमथने नारायणी नमस्तुते। ओम लक्ष्मी लज्जे महाविद्ये श्रद्धे पुष्टि स्वधे ध्रुवे महारात्रि महाविद्ये नारायणी नमस्तुते। मेदे सरस्वती वरे भूतिवा भ्रमितामसि नियते त्वं प्रसीदेशे नारायणी नमस्तुते। सर्वस्वरूपे सर्वसे सर्वशक्ति समन्विते भयविस्त्रायिनो देवी दुर्गे देवी नमस्तुते। एतत्ते वदनं सम्यं लोचनं त्रयभूषितं पातनं सर्वभीतिभ्यो नारायणी नमस्तुते। ज्वालाकरालमतुग्रमशेषासुरशोधनं त्रिशूलं पातु नो भीतरे भद्रकाली नमस्तुते। हिनस्तिं दत्ते जेदानीं सुनेनापुर्यया जगत् सघण्टा पातु नो देवी पापेभ्यो नः सुतानिव। ओम शूरासुर्वशापङ्क चत्यस्ते करज्ज्वलः शुभाय खड्ग भवतु चण्डिके त्वा नताभयम्। रोगानशेषा नपंसि दुष्टां रुष्टातु कामान् सकलानभीष्टान् त्वामाश्रितां न विपन्नराणां त्वामाश्रिताया श्रयतां प्रयान्ति। एतत् कृतं यत् कदनं त्वयाद्यं धर्मद्विषादेवि महासुराणां रूपैरनैकै बहुधात्ममूर्ति कृत्वाम्बिके तत् प्रकरोति कन्या। विद्यासु शास्त्रेषु विवेकदीपे स्वादेषु वाक्येषु च गातुधन्या मम त्वकरति महान्धकारे विभ्रामयते तदतीव विश्वम्। ओम रक्ष्यांसि यतग्रविशात्सुनागा जत्तारयादस्सुबलानि यत्र दाबानलो यत्र धार्तिमध्ये तत्र स्थिता त्वं परिपासि विश्वं विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिका धारयसीति विश्वं विश्वेशवन्द्या भवति भवन्ते विश्वाश्रयाजे त्वयि भक्ति नम्रः। देवी प्रसीद परिपालय नोरिभीते रनित्यं यथा सुरवधा दधुनैव सद्यः पापानि सर्वजगतां प्रशमं मयासु उतुपातपाकजनिता समहोपसर्गान्। प्रणत्ताना प्रसीदत्वं देवी विश्वार्तिहारिणी त्रैलोक्यवासिनामिड्ये लोक।